गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। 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 गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्।
गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्।
गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सूर्यविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्।
गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं। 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 गजाननं भूतगणादिसेवितं कपीतजम्बूफलचारुभक्षणम् उमास्तं सुविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं।